मूर्तिभेदं विरूपाक्षं विश्वरूपाय वै नमो नमः। सद्योजातं प्रपद्यामि सद्योजाताय वै। ॐ शिवाय नमः। ॐ महेश्वराय नमः। ॐ शम्भवे नमः। ॐ विनायकरे नमः। ॐ शशिरेखाय नमः। ॐ वासुदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कपर्दिने नमः। ॐ नीलोहिताय नमः। ॐ शङ्कराय नमः। ॐ सोलभागे नमः। ॐ कण्ठाङ्गिरे नमः। ॐ विष्णुवल्लभाय नमः। ॐ जवेष्टाय नमः। ॐ मेघनाथाय नमः। श्रीगन्धाय नमः। भक्तवसाय नमः। भवाय नमः। षड्भाय नमः। त्रिलोकेशाय नमः। श्रीगन्धाय नमः। शिवभ्याय नमः। उगारे नमः। अन्धकारशोधराय नमः। गङ्गाधराय नमः। कालकालाय नमः। प्रभाषेणे नमः। भीमाय नमः। वरसुस्थाय नमः। मृगपाले नमः। जटाधराय नमः। नीलासवासिने नमः। रोचने नमः। कठोराय नमः। चौरान्तकालाय नमः। वस्त्रघ्राय नमः। सर्वविधाय नमः। प्रेमोर्ध्ये नमः। अनेश्वराय नमः। परमात्मे नमः। सोमसोमाय नमः। पञ्चवक्त्राय नमः। सदाशिवाय नमः। विश्वेश्वराय नमः। वीरभद्राय नमः। गणनाथाय नमः। वक्षुभ्याय नमः। सूक्ष्मतवे नमः। जगद्गुरवे नमः। व्योमकेशाय नमः। चारित्राय नमः। तद्वायुः तदात्मतः सत्यं तत्पुरो नमः। सर्वमङ्गलमाङ्गल्ये शरण्ये त्र्यम्बके देवी नारायण नमोऽस्तुते। योगिनां राम। रामलिङ्गेश्वरस्वामिदेवताभ्यो ब्रह्मणे परमात्मने। सर्वమంగళమాంగళ శ్రీ ఏకాదశి సందర్భంగా శ్రీ మహావిష్ణువు సాక్షాత్తు పార్వతీదేవి చెల్లి కావున పరమేశ్వరునికి అన్నపూర్ణేశ్వరి స్వామితో ప్రత్యేకంగా ఏకాదశి సందర్భంగా రామలింగేశ్వర స్వామి అన్నాభిషేకం చేసి ఆ అన్నమున ప్రతి ఒక్కరు స్వామివారి ఒక మెతుకు తీసుకున్న పూర్వజన్మ మరో ఉండదని శాస్త్ర పురాణం చెబుతుంది. కనుక తప్పకుండా స్వామివారి అభిషేకం చేసి పూర్వం పాండవులు కూడా ఈ శాస్త్రాన్ని పాటించారని శివపురాణం చెబుతుంది. ప్రతి ఒక్కరు స్వామివారి తొలి ఏకాదశి అనగా పౌర్ణమి ఏకాదశి ముందు ఈ ప్రత్యేక పూజ చేస్తున్నాం కనుక స్వామివారికి ప్రతి ఒక్కరూ పూజా కైంకర్యం చేసి ఆ స్వామివారి నైవేద్యాన్ని పెట్టి మంగళహారతి ఇచ్చి రామలింగేశ్వర స్వామి ఈ కర్పూర హారతిని ఎవరు స్వీకరిస్తారో